सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कदाचित् कश्चन कृषिकः क्षेत्रं कर्षन् आसीत्। तदवसरे हलस्य अग्रं तस्मिन् क्षेत्रे निवसतः शशपरिवारस्य बिलम् अस्पृशत्। हलस्पर्शात् शशस्य बिलं विनष्टं जातम्। तस्मात् बिलस्थाः शशशिशवः भीत्या धावनम् आरब्धवन्तः। श्वेतवर्णानां शशानां धावनं दृष्ट्वा सः कृषिकः नितरां सन्तुष्टः। सः कर्षणं परित्यज्य एकं दण्डं गृहीत्वा शशानाम् अनुसरणं कृतवान्। दण्डेन भूमिं पुनः पुनः प्रहरन् सः अधावत्। कश्चन सन्न्यासी दूरात् एव शशानां धावनं कृषिकस्य अनुसरणं मारणप्रयासं च अपश्यत्। सः कृषिकम् उपसर्प्य अपृच्छत्, भोः, किम् एतत् करोषि इति। एते शशशिशवः भीत्या धावन्ति, तेषां धावनस्य दर्शनम् आनन्दाय। अतः अहं तान् अनुसृत्य धावामि। मां दृष्ट्वा भीत्या ते धावनवेगं वर्धयन्ति। अहं दण्डेन प्रहरन् तेषां भीतिं वर्धयामि इति उक्तवान् कृषिकः। अन्यस्य असहायकतां दृष्ट्वा आनन्दप्राप्तिः न उचिता। ये असहायकताम् अनुभवेयुः तेषां मानसिकक्लेशम् अवगन्तुं प्रयासः करणीयः अस्माभिः, सन्न्यासी अवदत्। कृषिकः किमपि प्रतिवचनं न उक्तवान्। सन्न्यासी पुनः अवदत्, यदि कश्चित् बलशाली जनः आक्रमणं कृत्वा भवान् मातापितरौ बान्धवान् च मारयित्वा भवन्तम् असहायं कुर्यात् तर्हि भवतः कीदृशी दुर्दशा भवेत् इति चिन्तय सकृत्। कृषिकः सन्न्यासिनः मुखं निर्निमेषम् अपश्यत्। सन्न्यासी पुनरपि अवदत्, यथा शैशव बाल्य तारुण्यादयः सुखदुःखादिसंवेदनाः च अस्माकं भवन्ति तथैव भवन्ति पशवादीनामपि। बाल्ये मातापितृभ्यां भवतः पोषणं कृतं, रक्षणं च परिकल्पितं। तस्मात् इदानीं भवान् दृढकायः समर्थः च जातः अस्ति। एते शशशिशवः अपि भवादृशः एव। लघवः ते, इदानीम् असहायकः। पालनं पोषणं रक्षणं च ते अपेक्षन्ते। एतादृशाः न पीडनीयाः अस्माभिः, अपि तु रक्षणादिव्यवस्थां परिकल्पयितुं प्रयासः करणीयः। यस्य बलं स्यात् सः एतादृशं कार्यं कुर्यात् अवश्यम् इति। स्वस्य दोषं ज्ञात्वा सः कृषिकः सन्न्यासिनं क्षमां याचितवान्।